ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ दुर्गासूक्तम्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुं शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवातोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरिताति पर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यविता तनूनाम् कृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चा आग्ने तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायदस्व गोभिर्दुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोकह्यमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। श्रीदुर्गार्पणमस्तु।